ॐ श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः। श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्ध स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवन्तः शरीरस्थं तान् विद्दशासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वः बलारोग्य सुखप्रीतिविवर्धनाः यस्या स्निग्धा स्थिरः हृद्या आहाराः सात्विकः प्रियाः। कट्वं ललवणाप्युष्ण तीक्ष्णरुचिविदाहिनः आहारा राजयेष्टा दुःखशोकामयप्रदाः। यातयामं गतस्यं पूतिपूर्यशितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसः प्रियम्। अफलाकाङ्क्षिभिर्यज्ञः विद्धि दृष्टो य इच्छते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञविद्धि राजसम्। विधिहीनमसृष्टात्रं मात्रहीनमदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुः प्राज्ञ पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरवाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाक्यायं तप उच्यते। मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरत्येतत् तपोमानसमुच्यते। श्रद्धया परया तपः तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं
राजसं चलमध्रुवम् मूढः ग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्साहदानार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानं दीयतेऽनुपयाकिरणो देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रायुपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृत्वमज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्राह्मणास्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशंस्ते कर्मणि तथा सच्छब्दप्रार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थायं सद्दित्यो वाभिधीयते अश्रद्धया हृतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेप्तनो इह ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः।